चला म्युझिक रेडी का? रेडी. लाईट रेडी का? रेडी. टीम रेडी का? रेडी. गणपती बाप्पा मोरया. काम. शौर्यं धैर्यधरस्य खड्गकलितं रूपं तथा भायुतं जेयं नाट्यमिदं विभातु सततं झङ्काररम्याकुलं नाट्यं मञ्जुलनादवैभवयुधं मानापमानं तथा संगीतं सुहृदाञ्जलिप्रमुदितं भूयात् सदा नन्दनम्. शिक्षण प्रसारक मंडळी संस्थायाः सर परशुराम भाऊ महाविद्यालयस्य प्रदत्ताधिकार स्वायत्तस्य संस्कृत विभागेन सप्रमोदं प्रस्तूयते संगीतमानापमानं. कुसुमिनी पूर्वमेव कथितं मया तातः कुप्यतु वा दुष्यतु वा नाहं वरयिष्येतं दरिद्रं धैर्यधरम्. भामिनी असदृशमिदं तव समञ्जसायाः. तात उवाच यदि यदा हि दिनकरः अस्तमेष्यति तदा प्रवेक्षति धैर्यधरो दुर्गामन्दिरं शोभायात्रया. तत्पूर्वमेव प्रसादयितव्या भामिनी येन सा तस्य स्वागतं विधास्यति इति. प्रविशतु नामस शोभायात्रया महायात्रया वा नाहं तत्स्वागतार्थं विधास्मि. अत्याहितं दुर्दान्तम् उत्तराधिपतिं योधयितुम् अस्माकं पृथ्वीधरमहाराजेन विशिष्य नियुक्तो दण्डनायको धैर्यधरः. एतावत्सु सेनापतिषु नियुक्तेषु धैर्यधरं विहाय न कोऽपि स्वकार्ये यशो भजते. विगतमासद्वयात् तस्यैव विक्रमात् पराजयते उत्तराधिपतिः. एतावतः अस्ति तस्य विभवविक्रमस्य. कथं दूषयसितं दरिद्रमिति तातो द्रष्टुमिच्छति त्वां सीतामिव रामस्य द्रौपदीमिव पार्थस्य. कुसुमिनी किं नाम विक्रमेण यदि निर्धनो जनः अपि भवति धनुर्भङ्गः यन्त्रशफलनेत्रभेदो वा प्रापञ्चिकसुखस्य पताकास्थानं नूनमियं वैधेयता वैदेह्याः दुर्दिष्टं च द्रौपद्याः यत् सुदीर्घो वनवासः स्वयंवृतः ताभ्यामिति. मातावत् अनुचितमिदं चलति वा पूर्वमेव कथितं मया. हा हन्त स्थितेयमनलङ्कृता भामिनी हैव. भामिनी भावि धैर्यधरवधूः आगन्ता एव तव पतिः अधुना नूनम् अलङ्कुरुष्व तत्स्वागतार्थमात्मनम्. मा तावन्माम् इत्थमुपहस्य नाहमलङ्करोमि न वा वरयिष्येतं दरिद्रं धैर्यधरम्. तदेव प्रष्टुकामहम्. आवयोर्भगिन्योर्विवाहो स्याताम् एकमण्डपगतौ इति विचिन्त्य तातेन यदासि लक्ष्मीधरवर्याय दातुं प्रतिष्ठा तदा नेच्छामि तं वरयितुम् इति पराङ्मुखे असि. अथ किं 25 लक्षरूप्यकाणां प्राप्तिः भवत्याः पत्युः विलासधरवर्यस्य. तर्हि किमर्थं 24 लक्षस्य पतिं वृणे? पूर्वमेव कथितं मया नाहं वरयिष्ये तं दरिद्रं धैर्यधरमिति. धनिनी ननु वरे कथं
विवाहार्थं रचितोऽयो मण्डपः तत्रैव लक्ष्मीधरं वरयिष्यति भामिनी। लक्ष्मीधर सदृशः रूपधन संपन्नो वर एव युक्तो भामिन्यै। असह्यमिदं यत् स दरिद्रो धैर्यधरः भविष्यति भवतो भार्यावृत्तः। चिन्तनीयम् अस्मादृशैरपि यथा कियती भवता सङ्गतिः करणीया इत उत्तरमिति। किं वदति भवान् अथवा को भवतो दोषः? तं सेनापतिं धैर्यधरं शोभायात्रायाम् अवलोक्य लज्जयावनतं मे मस्तकम्। स एष धैर्यधरः बहिस्तात् सेनापतिः अभ्यन्तरे च पुनर्भार्यावृत्तः इति कर्तर्योर्निग्रहिष्यति भवन्तः। यदि नाम तातपादस्य जामाता भविष्यं स्पष्टमवदिष्यम्। यथा विवाहामि भवदीयां द्वितीयामपि पुत्रीं वरं तद्दरिद्रधैर्यधरसम्बन्धात्। अपि दृष्टं कीदृशम् उपसन्ति मां श्रीमन्तः ग्रामस्थः धैर्यधरमधिकृत्य? तद्विषये चिन्ता मास्तु, नैव स्थास्यति भामिनी विवाहवेद्यां धैर्यधरमुद्वोढुम्। अनलङ्कृतं धैर्यधरवराकम् अलङ्कृतं च मां विलोक्य जनाः मामेव मन्यन्ते तातपादस्य जामातरम्। सावधानं सावधानं, प्रविशति धैर्यधरः। तिष्ठत सर्वथा अलङ्कृतं मे कायं पश्यत। तस्य च शिखण्डहीनमुष्णीषं रिक्तं कण्ठं शून्यौ कर्णौ वशिकौ करौ विलोकयत। ततो ज्ञास्यते भवद्भिः किं वास्तवमन्तरं श्रीमत्सु दरिद्रेषु चेति। तात न किमपि कारणान्तरं मम त्वरायाः मासद्वयस्य युद्धविरामसन्धिं भङ्क्त्वा पुनराक्रमिष्यति उत्तराधिपतिरिति ध्रुवमाशङ्के। न तर्हि स्थातव्यमत्र मया। विवाहमेनम् अद्यैव सम्पाद्य अनुज्ञातव्योऽहं शिबिरं प्रति गन्तुम्। अलं चिन्तय, विश्रब्धेन स्थातव्यं भवता दिनद्वयम्। मासद्वयस्य खलु युद्धविरामः। न हि एतावत् दरिद्रः स उत्तराधिपतिः यद् विन्द्यात् कृतं सन्धि। यदि सेनापतिर्भविष्यमहं तर्हि न मासद्वयस्य अपि तु वर्षद्वयस्य विरामं स्वीकरिष्यम्। ऐश्वर्यदारिद्र्योर्न खलु विषयोऽयं युद्धतन्त्रं विशिष्यते अत्र। दैवबलादेव न भवान् अस्माकं पृथ्वीधरमहाराजस्य दण्डनायकः। आस्तां शैलधर, आस्तां तावत्। तात नूनं त्वरयितु कामयि, शीघ्रं सम्पाद्य मङ्गलम्। तत्पश्यामः श्वः। सद्य एव सम्प्राप्तो भवान् भगवतीं दुर्गां वन्दतां प्रसादं च गृह्णीतां भामिन्याः। कुसुमिनी, अयि कुसुमिनी, भामिनी न दृश्यते अत्र। आगन्तुं न इच्छति सा। भामिनी, अयि भामिनी, बहिरायाहि, मास्तु ते लज्जा। पूर्वमेव कथितं मया तात, नाहम् आगच्छामि, ध्रुवं न गच्छामि। धनिनी ननु वरये कथं अधनं, धनिनी ननु वरये कथं अधनं, पतिरधनो यदि निधनं भामा विफलयते सुगुणं, धनिनी ननु वरये कथं अधनं। हेयं वैधेयता कन्यायाः। तिष्ठतु धैर्यधरवर्य, तामहं तिष्ठतु स्वीकृत्य। परिश्रमोऽयं तात। किमिति निर्बन्धवन्दनाकार्यतयं प्रतिनिवर्तेऽहं। दुर्गायाः दर्शनं नाम युद्धसङ्केत एव साक्षात्। तिष्ठतु धैर्यधरवर्य, अलं कुपित्वा। नाहं कुपितः, नापि मन्ये उपमर्दमिमं। किन्तु न मे कर्तव्यं भवतः पुत्र्या, यतोहि अनार्या सा ध्रुवं भार्या, अनार्या सा ध्रुवं भार्या, अनार्या सा ध्रुवं भार्या, अगणयति स्वपतिमति पूजित नरवर्वरित देव कार्यम्, अनार्या सा ध्रुवं भार्या, अनार्या सा, अनार्या सा, अनार्या सा। अथ भामिनी एकमासं रणभूमिमधिवसेत्, ततोपि यदि काङ्क्षेत लक्ष्मीधरं विवहेदिति तत् पिता सूचयते। तदनुसारं सा वनमालेति नाम सन्धार्य निगूढा शिबिरे स्थिता धैर्यधरस्य पराक्रमम् अनुभवति। तस्याश्च मनसि धैर्यधरविषयकः स्नेहो वर्धमान इति भामिन्याः सेवको विलासधरमाख्याति। ततः भामिन्याः चित्तं परिवर्तितम्। अपि नाम सावराकं धैर्यधरं। यद्येवं
किं नाम जीवितस्य फलम् अस्मादृशां लक्ष्मीपुत्राणां किमिदानीं मया चरणीयं येन धैर्यधर पराङ्मुखी भूत्वा श्रीमन्तं लक्ष्मीधरं ऋणयात् स अहो सर्वोत्तम विलासधरवर्य लक्ष्मीधरवर्य किमिति रणाङ्गणे मञ्जूषेयं गृहीता भवता कुत्र भवतः खड्गं महोदय सप्तसागरसारभूतानि रत्नानि कनकाभरणानि च वर्तन्ते तस्यां मञ्जुषायां जयिष्यामि भामिनीं पराजयिष्ये च तपस्विनं धैर्यधरं लक्ष्मीधर रणाङ्गणमिदं किमत्राभरणैः कुत्र भवतः खड्गखेटकं यथा वदामि तथा यदि नाचरति भवान् तर्हि गतैव भामिनी भवदस्ततः श्रूयते यथा यथा दिनानि परिवर्तन्ते तथा तथा भामिन्या मनो अपि परिवर्तते धैर्यधरे वर्धते तस्यानुकूलता प्रत्याहितं किमिदानीं विधेयमस्माभिः इदानीं भवता दर्शयितव्यो विक्रमः कुत्र भवतः खड्गं किमर्थं नावगच्छति भवान् स्थापयतु तां पेटिकाम् अथ श्रूयतां किं करणीयम् अस्माभिरिति श्रूयताम् शूरोऽस्मि इति भामिनीं दर्शनीयम् कथं नाम तत्साध्यं पश्यतु भवान् ह्येव शिबिरे सडिण्डिममुद्घोषितं यथा रिपुसेनायाः लघुगुल्माः रात्रौ लुण्ठनार्थं विचरन्ति इति तत्राहं गमिष्यामि लुण्ठुको भूत्वा भामिनीमालापयिष्ये यदा भीता सा आक्रोशं करिष्यति तदा भवान् अकस्मात् तत्र प्रविश्य तां मोचयतु यथा उर्वशी मोचिता पुरूरवसा किन्तु यदि भवानी वयोद्धुमारभते मां तर्हि न योत्स्यामि खड्गधारिणा भवता आलापितो द्रुतं पलायिष्ये अभ्यासम् इदानीं कुर्वः स्वीक्रियतां खड्गमिदम् अधुना एषा धृता मया भामिनी का भामिनी कुत्र भामिनी नात्र भामिनी अभ्यासमात्रार्थम् इयं भामिनी धृता मया इदानीम् आलापये कन्यके निष्कास्य दियन्तामाभरणानि सत्वरं मा तावत् स्वजीवितेन क्रीडित्वा महोदय स्वीक्रियन्तां मे आभरणानि गृह्यतां मे वित्तं किन्तु दयास्तु मयि लक्ष्मीधर अभ्यासोऽयम् खड्गमिदं मे स्वीकरोतु मास्तु भवत्खड्गं मलीमसक्लिन्नं मे खड्गमुज्ज्वाल्य साधयावः कार्यं गच्छावः प्रविशन्तौ चौरान्वेषणाय जागरूकौ धैर्यधरशीलधरौ पुष्पमालोपवनं तत्र वनमालामालोक्येतां ततः परं शीलधर युद्धस्य कारणात् उज्जितमिदं गृहं पुनरुद्योषितमिति दृश्यते अथ किं न रिपुलिदानीं प्रभविष्यति इति जना मन्यन्ते भवद्विजयेन अतएव शनैः शनैः प्रतिनिवर्तन्ते ते स्वग्रामकेदारान् तथापि मन्ये ईषत् त्वरितमेतैः अथवा किं त्वरितं ममैव प्रमादोऽयं यत् युद्धज्वरे किञ्चिदिव शान्ते अभवम् अहं विवाहसङ्कल्पनिरतः ततः प्राप्तावकाशः रिपवः अभिभवितु कामा इदानीं वरं यत् शीघ्रमेव प्रतिनिवृत्तोऽहं नो चेत् अवामर्दयिष्यन्ति प्रदेशमिमं लुण्ठकव्याजेन इत्थमेव चेत् अवहिता भवामः लुण्ठका अपि नश्येयुः कैश्चिदेव दिनैः सत्यमेव यद्भवाना पश्य कथं दीनमुखोऽयं चन्द्रमा याचते मां साहाय्यम् आरोहन्ति यथा मेघास्तथा नितरां भीतोऽयम् शीलधर
केयं कास्ति सा चन्द्रमुखी अपि दृष्टपूर्वा चन्द्रिका खल्वियं चन्द्रिका खल्वियं रचिता स्नेहात् कमलाङ्गणे श्यामलं श्यामलं मेघं तस्कारमिति मनुते चन्द्रिका खल्वियं चन्द्रिका मार्गणं लघुदशदिशा मार्गणं लघुदशदिशा मार्गणं लघुदशदिशा भुवनं सकलमाप्तं भुवनं सकलमाप्तं सद्यो रभसा लभते ध्रुवं निमिषमेवोदिता चन्द्रिका खल्वियं चन्द्रिका खल्वियं चन्द्रिका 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 खल्वियम् शीलधर केयं किङ्कुलिना एकाकिनी किमिति अटति वाटिकायाम् अपि न जानाति चौरसूचनाम् शीलधर पृच्छताम् आर्ये अस्मद्दण्डनायको धैर्यधरो भवतीं प्रष्टुकामयति तथा का भवति किं कुलीना किमर्थमत्र भ्रमति अपि न भीतरिपुभ्यः अथवा कर्जेभ्यो मेघेभ्यः कियत् पृच्छसि योगवत् पूर्वमेव रिपुचौरेभ्यः सा भीता तदुपरि तव प्रश्नानां सन्तताघातः आर्ये कृपया कथ्यतां भवद्वृत्तान्तः अहं वनमाला अनुजया पुष्पमालया पित्रा च सह निवसामि गेहेऽस्मिन् अस्मदीयम् उद्यानमिदम् इदमेव साधनं नो जीवितस्य समारब्धे युद्धे प्रोषिता वयं तत्समाप्तौ पुनरागता धनाभावेन रिपुश्रेणीम् उद्घोषणां निशम्य पित्रा समादिष्टं जागरणाय प्रतिहाराय च आदिनम् उद्यानकार्यात् श्रान्तः स भवति अद्यत्वे पुनः पुष्पमालापि न जागरयितुम् अपारेत् अतो प्रतिहारित्वं निर्व्यूढम् शीलधर कोऽयं तव कार्यस्य परिणामः ललनाभिरपि जागरणीयं भवतीति परं वर्तते हि भटस्थानमेकशब्दान्तरे तर्हि विश्रब्धं स्थातव्यं सर्वैः सुखं सन्तु भवतां भटाः सानन्दम् अहं प्रतिहारी भवामि अत्र यही शीलधर न जातु दृढा तव प्रतिहार योजना पश्य न सा इतोपि गृहं प्रविष्टा महोदय द्रष्टव्यानि नैकानि भटस्थानानि अथ यदि भवान् अत्र स्थास्यति तर्हि चोरितं भवतो हृदयम् इति वदिष्यन्ति जनाः किमेतत् जल्पितम् गच्छाग्रता अथ सा तु तिष्ठति तथैव भामिन्याः सम्भ्रान्तौ स्थिताया लक्ष्मीधरविलासधरौ प्रविशतः विलासधरश्चौरनेपथ्ये भवति अथ तस्य चौर इति नाटनात् प्रागेव तत्र वास्तवाश्चौराः प्रविशन्ति एतौ च निश्शस्त्रौ विधाय लुण्ठन्ति वृक्षस्थाणौ च बध्नन्ति भामिन्या आक्रोशं श्रुत्वा शीलधर धैर्यधरौ प्रविशतः चौराश्च निगृह्णितः ततः दिष्ट्या जीवामि विलासधरवर्य कथमस्ति भवान् सम्यक् अस्मि लक्ष्मीधरवर्य विलासधरवर्य अपि भवन्तौ बन्धम् ईदृशं प्राप्तौ वनमाले एतौ खलु श्रेष्ठौ गृहपति मोचयतौ बन्धनात्
यावदहं प्रेषयामि रक्षणे एतयोः रक्षार्थम्। हा। ब्रूतं न जानीते धैर्यधर महोदयः यद् भवन्तौ चौरव्याजेन माम् अपहर्तुं प्राप्तौ इति। कथं स जानीयात् आवयोरेव कपटमिदम्। स तत् कपटं न जानीयात् इतः परमपि इति चेत् भवतोराकाङ्क्षा, तर्हि न स जानीयात् का अहमिति अपि सम्मतमिदम्। सम्मतौ द्वावपि समयस्यास्य निर्बन्धौ। धैर्यधरेण मन्तव्यं यथा छन्दतो यत्र तत्र भ्रममाणो प्राप्तौ आवामत्र द्रुतौ च लुण्ठकैरिति न स्थास्या वा इदानीमत्र भामिनि त्वमेव त्रायस्व सङ्कटात् अस्मात्। तथा भवतु, किन्तु दृढं स्मर्तव्यो मे समयः। विलासधरवर्य मन्ये धैर्यधरेण मिलित्वा द्रव्यं गृहीत्वा एव गन्तव्यं। मास् प्राक्षिः त्यजतत्। एहि शीघ्रं शीघ्रम्। असमञ्जसो द्रव्यैकदृष्टिः खलु लक्ष्मीधरोऽयम्। अथवा किमर्थं स उपहसनीयः? तथैव खल्वहमासम् यस्या मूल्यं स्म उद्घोष्यते 24 लक्षं 25 लक्षम् इति विवाहापणे, परं न विनिमेयोः प्रणयोलाभेन आनन्दनिधानमेव खलु प्रेम। उक्तं हि दृढोय प्रेमा नादधे लोकं मना। दृढोय प्रेमा नादधे लोकं मना। दृढोय प्रेमा नादधे लोकं मना। द्यवि जल नहीं करत भास्करता में विकसते नवानयने। दृढोय प्रेम हाँ दृढोय प्रेमा नादधे लोकं मना। दृढोय प्रेमा नादधे लोकं मना। पीडित जन दर्शने स्वसुखानां त्याग करणं। जन भयहरणं क्षेममयं सदयं दैवकार्यं। दर्शनमपि गुणिनां वर्धयेत् प्रेमलहरिः। गुणरसपानं मेकस्त्वं सा। गुणरसपानं मेकसुखं प्रेमाभिदयाख्यात्यक्षरम्। दृढोय प्रेमा नादधे लोकं मना। दृढोय प्रेमा नादधे लोकं मना। नादधे लोकं मना। नादधे लोकं मना। अपि गतौ लक्ष्मीधर विलासधरं कथं न प्रतीक्षितवन्तौ माम्? तदास्तां भाषमाणस्थितं तूष्णीं। वनमाले विलासधरवर्येण कस्य परिचयः? उद्यानमिदं सामन्तस्य तस्य वृत्तिभूमौ, अतो मे परिचयः। तदास्तां तावत्। महोदय, खड्गमिदं प्राप्तं मया अत्र। उत्कीर्णं च तत्र लक्ष्मीधरवर्यस्य नाम। अयुक्तम् एताभ्यां सामन्तमन्याभ्यां स्थातुमत्र शिबिरे। वनमाले, त्वमेव खलु शूरकरा। लक्ष्मीधरस्य खड्गम् अभवत् तव प्रयोगाय। निष्कास्य तयोर्नाम्नि सामन्तसूच्याः मन्ये कर्तव्यस्तत्र तव समावेशः। उपायनत्वेन च स्वीकुरु तस्य लक्ष्मीधरवराकस्य आभरणानि। मा दीयन्ताम् आभरणानि तानि मह्यं, नाहं स्पृहयामि तेभ्यः। किन्तु त्वादृशीं स्वामिनीं लब्धुं नितराम् उत्सुकमिदं धनम्।
शरणागतं तत्रायेथः स्वीकुरु वनमाले शरणागतमिदं धनं मद्वचनात्। स्वीकरिष्ये धनमिदं यदि समयत्रयं मे सम्मतः भवता। सम्मता मे सर्वेऽपि भवत्याः समयाः। वद के ते समयाः? प्रथमं तावन्निरस्यतां भवद्विचारः सामन्तसूच्या लक्ष्मीधरविलासधरवर्ययोः नाम्नोर्निष्कासनस्य मम च तत्र समावेशस्य। अनुमतं मे। किमितः परम्? ये हि परिवारा अनाथाः सञ्जाताः पुरुषाणां पतनेन तेषां साहाय्यार्थं व्ययीकर्तुम् इच्छामि धनं यल्लभ्यते विक्रिय इमानि आभरणानि। वनमाले लज्जितस्तव दाक्षिण्येन सानुक्रोशतया च धैर्यधरः तथा क्रियताम्। किमितः परम्? यदिदम् उपकृतं मयि तस्य किञ्चिदिव निष्कृतये स्वीक्रियतां खड्गमिदम्। यथा हि दृश्यते आभरणानां तृष्णा ललनासु तथैव आयुधानां तृष्णा भवति योद्धॄणां मनस्सु। भवतीव तां त्यक्तुम् अक्षमोऽहं सर्वथा। दीयतां तत्खड्गम्। इदानीं शोभते खलु तत्खड्गम्? भवानपि शस्त्रेण शोभते वीरः न तथा पुनराभरणैः। वनमाले स्थाप्यन्ताम् इमानि आभरणानि भवत्सकाशे एव। पृथ्वीधर महाराजस्य वचनात् दास्यामि ते द्विगुणानि दीनानां साहाय्यकार्यार्थम्। यथाह भवान्। स्थापयामि च भटस्थानम् अत्रापि। जातं युवति मनो दारुणरणमकररुचिरः। जातं युवति मनो दारुणरणमकररुचिरः। जातं रणभजनं प्रापञ्चिकममररुद्रः। जातं युवति मनो दारुणरणमकररुचिरः। रमणी हृद्वं सोऽयं रमणी हृद्वं सोऽयं साहस सरसी निरतः। यशूरः सहि विजयः यशूरः सहि विजयः शुभयश एतत्प्राप्तं युवति मनो दारुणरणमकररुचिरः। जातं युवति मनो दारुणरणमकररुचिरः। जातं युवति मनो। धैर्यधरस्य पराक्रमेण सन्तुष्टः पृथ्वीधर महाराजः तस्मै 25 रूप्यकाणां वृत्तिं च चन्द्रत्रयस्य च श्रेणीं प्रदत्ते। भामिनी अर्थात् वनमाला धैर्यधरेण सह प्रेम्णि निमग्ना। तातपादान् मेलितुं धैर्यधरः आगमिष्यतीति हेतोः तस्य कृते शृङ्गारं रचयन्त्याः तस्याः अतिशयिता सम्भ्रमपूर्णा त्वरा जायमाना। कुसुमिनी, आई कुसुमिनी, कः कालस्त्वां प्रतीक्षे अद्यापि विलम्बिता एव। कुसुमिनी। किमिति मां प्रतीक्षते भवती? आगमिष्यति धैर्यधरवर्येऽपि। अयि भामिनी, धैर्यधरवर्येण लब्धा 25 लक्षस्य रूप्यकाणां वृत्तिः उष्णीषस्य च त्रिचन्द्रधारिणः सम्मानः। सत्यं किल? ध्रुवं प्रियं न। अत एव खलु शीघ्रम् अपेक्षिता आसिः। नावगच्छामि के परिधेया एतावत्सु अलङ्कारेष्विति। पश्य, इयं मुक्तामरकतमाला परिधेया अथवा सा सुवर्णमाणिक्यमाला। वद। किमर्थमेते अलङ्काराः? वनमालाया ये अलङ्काराः त एव परिधातव्याः। अपि च न स्पृहयति सा आभूषणेभ्यः। तर्हि वद, सौवर्णानि किमर्थम् आभूषणानि इमानि? यथा हि स वञ्चितवान् मां स्नेहेन तथैव मत्कृता वञ्चनीयम्। यदा तेन मेलनं भवति तदा प्रतिवारं भिन्नभिन्नरूपः प्रतिभाति सः। तर्हि वद, किमर्थमहमेव गच्छामि वनमाला भूत्वा? स तु न प्राप्तः अत्र, नापि गतासि त्वं। तर्हि कुत्र भवतोर्मेलनम्?
स्वप्ने प्रतिरात्रं भवति न मेलनं यदा स निकटमागत्य मां पर्यहसत् तदा स्पष्टं मया कथितं न ददे वचनं न ददे वचनं नाथ न ददे वचनं नाथ न ददे वचनं नाथ न ददे विनयहीन वचननाथ न ददे वचनं नाथ न ददे वचनं रणरुचिरारी रणरुचिरारी विन्युक्ता सप्रिये विन्युक्ता सप्रिये विनयवतीयं विनयवतीयं नाथा न ददे वचनं नाथा न ददे वचनं न ददे वचनं न ददे वचनं न ददे वचनं अथ अवकाशं स्वीकृत्य शीलधरे अपगते सेनासञ्चलं निरीक्षितुं धैर्यधरो वनमालां नयति। इदानीं धैर्यधरो वनमालास्नेहेन सम्पृक्तः, किन्तु आत्मनः परोक्षं तया सैनिका अवकाशाय अनुमता इति श्रुत्वा कुपितः। ततः एतावती मे दण्डनायकस्य कार्यकाले न कदापि प्रमत्तमीदृशं मया। प्राप्तावकाशो गतशीलधरः, श्रान्ता व्रणिता सैनिकापि निवृत्ताः, तदभावे रिक्तं मे जीवनम्। मन्ये नितराम् उपहासविषयोः मध्ये वरमभविष्यत् इति नानेषं वनमालां सञ्चलनदर्शनार्थम्। धिङ्माम् कथं विस्मितोऽहं तस्याः स्मितेन कपोलगतेन। महान्तम् अपराधं वहामि युष्मासु प्रियसैनिकाः। अथवा किम् अपराधं? शीर्षे धृतोऽयं चन्द्र एवापराध्यति। कथं हि शीलधरादयो गता माम् अपृष्ट्वैव केन दत्तावकाशः? केयं वनमाला अनधिकारात् यया दत्तस्तेभ्यः परिहारः कुत्र सा? कथम् इतोपि नायाति? कथम् इतोपि नायाति? कियन्तं कालं स्थितोऽस्म्यहम्? स्थापयन् मम सेनानि नेपथ्यम् अपि बधिरायन्ते सर्वे। इयमहम् आगतास्मि महोदय, न स्मर्यते कुत्र स्थापितं व्यजनमिति। आमाम् एहि यावत् शीघ्रम् आयाहि। ऐ कथम् इयम् आगतास्मिति श्रवणमात्रेण जपगतो मे आटोपः। इयमहम् आगतास्मि। एहि एहि कथं तस्य शब्दद्वयेनैव शान्तो मे क्रोधः। किमिदानीं व्यजनेन? आम्, प्राप्तमिदं व्यजनं। न कश्चित् उपस्करः अस्मादृशानां दरिद्राणां गेहे, तस्मान्न किमपि नश्यति, कथमपि कुत्रापि स्थापितं। नूनं सम्भ्रान्ताः मनया सम्पदा। वार्यतां कृपया क्रोधः। क्रुद्धोऽस्मीति मधुमधुरं भाषते इयं। तूष्णीं भूत्वा निशमनमेव उक्तमिदानीम्। अपि कुपितो भवान्? ध्रुवं करिष्ये यदादिष्टं मे। श्रीमतां गेहेषु कथं वर्तितव्यम् इति ज्ञायते चेत् सिद्धो मे मनोरथः। कृपया प्रबलं कार्यतां कार्यं, येन सा शिक्षित सेवाधर्मा। वनमाले मन्ये न त्वं समुत्पन्ना सेवायै। अपि स्खलितं मे किमपि? आम्, स्खलितं, दृढं स्खलितं। सत्यं तु उपवेष्टव्यं त्वयात्र, मया च वीजनीयासि। यदि भवान् ईदृशं मन्यते, कथं नाम सेवकैः कुशलैर्भाव्यं? किं कर्तव्यं त्वया कुशलया? अस्ति खलु विलासधरवर्यस्य भार्यायाः स्वसा भामिनी नाम।
किं तस्याः? तस्याः सेविकया भवितुं मया इति पितुराकाङ्क्षामि। अयुक्तं ते भामिन्याः सेविकया भवितुं। यदा मेलिष्ये तव पित्रा तदा कथयिष्येतं त्वामन्तरेण सिद्धाहं पितुराज्ञया भवतो भाविपत्नीं सेवितुं। किं च श्रुतं मया यत् भामिनी नितराम् उद्धता इति। न जातु सेवितव्या त्वया सा दर्पवती। नाहम् उत्सुका तां सेवितुं। धनित्वमेवात्र दोषभाक्। कामम् आगर्भात् भवेत् धनवत्ता। वित्राणि वा दिनानि अनिशं गुर्गुरायन्ते श्रीमन्तः किङ्करेषु। उपकृतास्मि यन्ना भामिनीं सेविष्ये। कथम् उपकृतासि? केन उपकृतासि? किमितोपि श्रोतव्यम् अधिकं मया। दाहं विना कृतमञ्जसा त्वया अञ्जनं मे लोचनयोः। वद, विश्रब्दं वद, कानितोपि दोषान् पश्यसि मयि? यदि पश्यामि दोषान् कथं कारं भवेत् सेवारतास्मि? न पश्यामि दोषान् भवति, अपि तु धनाढ्यतायां मन्ये सर्वेपि धनिनः शनैः शनैः यान्ति पदवीमिमाम्। नेदमनुमन्ये। सत्यं यद्महती वृत्तिः चन्द्रत्रय बिरुदं प्राप्तं, परं तत् पृथ्वीधरा महाराजस्य सेनापतिना न मया धैर्यधरेण। धैर्यधरोऽयं नैव पतिष्यति आढ्यतावर्तेषु। यास्ति सम्पत्प्राप्ता तां सत्कार्याय योजयितु कामये सततम्। मन्ये कुपितो भवान् मम समुदाचार अतिक्रमेण। न खलु न खलु। वनमाले गृहाण मानपट्टविदं मे येन भविष्यामि पुनर्धैर्यधरः। यथाह भवान्। किम् इतोपि कर्वाणि? देहि वचनं करिष्यसि यद् वदामि। किं तत्र वचनेन? आज्ञापयतु भवान्। प्रतिदिनम् अपाकर्तुं मानपट्टमिदं चिरं स्थातव्यं त्वया अत्र। आढ्यताडम्बरान् मां रक्षितुं स्वीकरणीयं मे साप्तपदिनं सख्यम्। पतितप्रायोऽयम् उद्धार्यो धैर्यधरः। एतावान् न मे विभवः। केवलं सेविकाहं भवतः पदे। बद्धासि वचनेन। न जानिषे कस्तव विभव इति। स्नेहेन ते विजितोऽस्मि, मयैव संवाहनीये ते पदे। प्रेम सेवाशरणं सुकरं जयतीव मां सुकरं जयतीव मां संवहानि ते पदे संवहानि ते पदे दास एवास्मि ते प्रेम सेवाशरणम्। त्रुटितो गणाबन्धः त्रुटितो गणाबन्धः सङ्गं सुखं लभेय सङ्गं सुखं लभेय कीर्तिरेष चन्द्रमा कीर्तिरेष चन्द्रमा तव समर्पित पदे प्रेम सेवाशरणं प्रेम सेवाशरणं प्रेम सेवाशरणं। स्वीकृतो हि भवतो निर्बन्धो मया। वनमाले वनमाले। स्वागतं स्वागतं भवताम्। अस्यताम्।
उत आगमन कष्टं विहितमद्य प्राप्ता मया संदेशा यथा नितरामनुरक्तो भवान् कन्यायां भामिन्यामिति संदेशास्ते मदन्तरेण स्युः न खलु धैर्यधरस्य विषय एवासन् आह पुनस्तदेव मास्तु दृष्टाया भवत्कन्याया भामिन्या स्मरणमपि दत्तं मयास्ति वचनं यथा वनमालामिमाम् उद्वहिष्ये इति का वनमाला इमां मे भामिनीं भामिनी कथं भामिनी वनमालेयं मे भवतो वनमाला एव मे भामिनी पूर्वं धिक्कृतस्तदा यदा भवान् तदा प्रेषिता सा मया भवत्कार्यं द्रष्टुं दृढप्रणयिनी सा भवतो विक्रमस्य दाक्षिण्यस्य च अथ किं स्वीकृतो वनमालया भवतो निर्बन्धः स्वीकरोतु भवान् अपि नवीनां भामिनीमिमां प्रियपराधिनी सैव भामिनी प्रियपराधिनी सैव भामिनी प्रियपराधिनी सैव भामिनी अङ्गीकुरु जनमेनं सदया अङ्गीकुरु जनमेनं सदया विमलां सुजनसङ्गतां दयिता विमलां सुजनसङ्गतां दयिता प्रियपराधिनी सैव भामिनी प्रियपराधिनी सैव भामिनी प्रियपराधिनी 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 सैव भामिनी सर परशुरामभाऊ महाविद्यालयस्य प्रदत्ताधिकारस्वायत्तस्य संस्कृतविभागेन सविनयं प्रस्तुतं सङ्गीतमानापमानं मूललेखनं कृप्रखाडिलकर संस्कृतानुवादः बापट श्रीनन्दः सहभागिनः छात्राः धैर्यधरः कुलकर्णी चिन्मयः भामिनी जोशी मिहिका तात आगवेकर आयुषः विलासधरः किल्लेदार स्वस्तिदः लक्ष्मीधरः भाले ज्ञानराजः अग्रजा पाटील शारदा कुसुमिनी कुलकर्णी अनुष्का शीलधरः देशपाण्डे श्लोकः दिग्दर्शनम् आगवेकर आयुषः जोशी मिहिका विशेषः धन्यवादः बापट श्रीनन्दः अद्दम मनीषा पाटस्कर चिन्मयः धन्यवादः।